वल्गत्तुरङ्गगजगर्जितभीमनादमाजौ बलं बलवतामपि भूपतीनाम् उद्यत्तिवाकरमयूखशिखापविद्धं त्वत्कीर्तनात् तमैवासुभिदामुपैति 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 वल्गत्तुरङ्गगजगर्जितभीमनादमाजौ बलं बलवतामपि भूपतीनाम्
उद्यत्ति वा कर्मयोगशिखा पविद्धं त्वत्कीर्तनात् तमैवासुभिदामुपैति वल्गत्तुरङ्गगजगर्जितभीमनादमाजौ बलं बलवतामपि भूपतीनाम् उद्यत्ति वा कर्मयोगशिखा पविद्धं त्वत्कीर्तनात् तमैवासुभिदामुपैति वल्गत्तुरङ्गगजगर्जितभीमनादमाजौ बलं बलवतामपि भूपतीनाम् उद्यत्ति वा कर्मयोगशिखा पविद्धं त्वत्कीर्तनात् तमैवासुभिदामुपैति वल्गत्तुरङ्गगजगर्जितभीमनादमाजौ बलं बलवतामपि भूपतीनाम् उद्यत्ति वा कर्मयोगशिखा पविद्धं त्वत्कीर्तनात् तमैवासुभिदामुपैति वल्गत्तुरङ्गगजगर्जितभीमनादमाजौ बलं बलवतामपि भूपतीनाम् उद्यत्ति वा कर्मयोगशिखा पविद्धं त्वत्कीर्तनात् तमैवासुभिदामुपैति वल्गत्तुरङ्गगजगर्जितभीमनादमाजौ बलं बलवतामपि भूपतीनाम् उद्यत्ति वा कर्मयोगशिखा पविद्धं त्वत्कीर्तनात् तमैवासुभिदामुपैति वल्गत्तुरङ्गगजगर्जितभीमनादमाजौ बलं बलवतामपि भूपतीनाम् उद्यत्ति वा कर्मयोगशिखा पविद्धं त्वत्कीर्तनात् तमैवासुभिदामुपैति वल्गत्तुरङ्गगजगर्जितभीमनादमाजौ बलं बलवतामपि भूपतीनाम् उद्यत्ति वा कर्मयोगशिखा पविद्धं त्वत्कीर्तनात् तमैवासुभिदामुपैति वल्गत्तुरङ्गगजगर्जितभीमनादमाजौ बलं बलवतामपि भूपतीनाम् उद्यत्ति वा कर्मयोगशिखा पविद्धं त्वत्कीर्तनात् तमैवासुभिदामुपैति वल्गत्तुरङ्गगजगर्जितभीमनादमाजौ बलं बलवतामपि भूपतीनाम् उद्यत्ति वा कर्मयोगशिखा पविद्धं त्वत्कीर्तनात् तमैवासुभिदामुपैति वल्गत्तुरङ्गगजगर्जितभीमनादमाजौ बलं बलवतामपि भूपतीनाम् उद्यत्ति वा कर्मयोगशिखा पविद्धं त्वत्कीर्तनात् तमैवासुभिदामुपैति वल्गत्तुरङ्गगजगर्जितभीमनादमाजौ बलं बलवतामपि भूपतीनाम् उद्यत्ति वा कर्मयोगशिखा पविद्धं त्वत्कीर्तनात् तमैवासुभिदामुपैति वल्गत्तुरङ्गगजगर्जितभीमनादमाजौ बलं बलवतामपि भूपतीनाम् उद्यत्ति वा कर्मयोगशिखा पविद्धं त्वत्कीर्तनात् तमैवासुभिदामुपैति वल्गत्तुरङ्गगजगर्जितभीमनादमाजौ बलं बलवतामपि भूपतीनाम् उद्यत्ति वा कर्मयोगशिखा पविद्धं त्वत्कीर्तनात् तमैवासुभिदामुपैति वल्गत्तुरङ्गगजगर्जितभीमनादमाजौ बलं बलवतामपि भूपतीनाम् उद्यत्ति वा कर्मयोगशिखा पविद्धं त्वत्कीर्तनात् तमैवासुभिदामुपैति वल्गत्तुरङ्गगजगर्जितभीमनादमाजौ बलं बलवतामपि भूपतीनाम् उद्यत्ति वा कर्मयोगशिखा पविद्धं त्वत्कीर्तनात् तमैवासुभिदामुपैति वल्गत्तुरङ्गगजगर्जितभीमनादमाजौ बलं बलवतामपि भूपतीनाम् उद्यत्ति वा कर्मयोगशिखा पविद्धं त्वत्कीर्तनात् तमैवासुभिदामुपैति वल्गत्तुरङ्गगजगर्जितभीमनादमाजौ बलं बलवतामपि भूपतीनाम् उद्यत्ति वा कर्मयोगशिखा पविद्धं त्वत्कीर्तनात् तमैवासुभिदामुपैति वल्गत्तुरङ्गगजगर्जितभीमनादमाजौ बलं बलवतामपि भूपतीनाम् उद्यत्ति वा कर्मयोगशिखा पविद्धं त्वत्कीर्तनात् तमैवासुभिदामुपैति
वल्गत्तुरङ्गगजगर्जितभीमनादमाजौ बलं बलवतामपि भूपतीनाम् उद्यत्तिवाकरमयूखशिखापविद्धं त्वत्कीर्तनात् तमैवासुभिदामुपैति वल्गत्तुरङ्गगजगर्जितभीमनादमाजौ बलं बलवतामपि भूपतीनाम् उद्यत्तिवाकरमयूखशिखापविद्धं त्वत्कीर्तनात् तमैवासुभिदामुपैति वल्गत्तुरङ्गगजगर्जितभीमनादमाजौ बलं बलवतामपि भूपतीनाम् उद्यत्तिवाकरमयूखशिखापविद्धं त्वत्कीर्तनात् तमैवासुभिदामुपैति वल्गत्तुरङ्गगजगर्जितभीमनादमाजौ बलं बलवतामपि भूपतीनाम् उद्यत्तिवाकरमयूखशिखापविद्धं त्वत्कीर्तनात् तमैवासुभिदामुपैति वल्गत्तुरङ्गगजगर्जितभीमनादमाजौ बलं बलवतामपि भूपतीनाम् उद्यत्तिवाकरमयूखशिखापविद्धं त्वत्कीर्तनात् तमैवासुभिदामुपैति वल्गत्तुरङ्गगजगर्जितभीमनादमाजौ बलं बलवतामपि भूपतीनाम् उद्यत्तिवाकरमयूखशिखापविद्धं त्वत्कीर्तनात् तमैवासुभिदामुपैति वल्गत्तुरङ्गगजगर्जितभीमनादमाजौ बलं बलवतामपि भूपतीनाम् उद्यत्तिवाकरमयूखशिखापविद्धं त्वत्कीर्तनात् तमैवासुभिदामुपैति वल्गत्तुरङ्गगजगर्जितभीमनादमाजौ बलं बलवतामपि भूपतीनाम् उद्यत्तिवाकरमयूखशिखापविद्धं त्वत्कीर्तनात् तमैवासुभिदामुपैति वल्गत्तुरङ्गगजगर्जितभीमनादमाजौ बलं बलवतामपि भूपतीनाम् उद्यत्तिवाकरमयूखशिखापविद्धं त्वत्कीर्तनात् तमैवासुभिदामुपैति वल्गत्तुरङ्गगजगर्जितभीमनादमाजौ बलं बलवतामपि भूपतीनाम् उद्यत्तिवाकरमयूखशिखापविद्धं त्वत्कीर्तनात् तमैवासुभिदामुपैति वल्गत्तुरङ्गगजगर्जितभीमनादमाजौ बलं बलवतामपि भूपतीनाम् उद्यत्तिवाकरमयूखशिखापविद्धं त्वत्कीर्तनात् तमैवासुभिदामुपैति वल्गत्तुरङ्गगजगर्जितभीमनादमाजौ बलं बलवतामपि भूपतीनाम् उद्यत्तिवाकरमयूखशिखापविद्धं त्वत्कीर्तनात् तमैवासुभिदामुपैति वल्गत्तुरङ्गगजगर्जितभीमनादमाजौ बलं बलवतामपि भूपतीनाम् उद्यत्तिवाकरमयूखशिखापविद्धं त्वत्कीर्तनात् तमैवासुभिदामुपैति वल्गत्तुरङ्गगजगर्जितभीमनादमाजौ बलं बलवतामपि भूपतीनाम् उद्यत्तिवाकरमयूखशिखापविद्धं त्वत्कीर्तनात् तमैवासुभिदामुपैति वल्गत्तुरङ्गगजगर्जितभीमनादमाजौ बलं बलवतामपि भूपतीनाम् उद्यत्तिवाकरमयूखशिखापविद्धं त्वत्कीर्तनात् तमैवासुभिदामुपैति वल्गत्तुरङ्गगजगर्जितभीमनादमाजौ बलं बलवतामपि भूपतीनाम् उद्यत्तिवाकरमयूखशिखापविद्धं त्वत्कीर्तनात् तमैवासुभिदामुपैति वल्गत्तुरङ्गगजगर्जितभीमनादमाजौ बलं बलवतामपि भूपतीनाम् उद्यत्तिवाकरमयूखशिखापविद्धं त्वत्कीर्तनात् तमैवासुभिदामुपैति वल्गत्तुरङ्गगजगर्जितभीमनादमाजौ बलं बलवतामपि भूपतीनाम् उद्यत्तिवाकरमयूखशिखापविद्धं त्वत्कीर्तनात् तमैवासुभिदामुपैति वल्गत्तुरङ्गगजगर्जितभीमनादमाजौ बलं बलवतामपि भूपतीनाम्
उद्यत्तिवाकरमयूखशिखा पविद्धं त्वत्कीर्तनात् तमैवासुभिदामुपैति वल्गत्तुरङ्गगजगर्जितभीमनादमाजौ बलं बलवतामपि भूपतीनाम् उद्यत्तिवाकरमयूखशिखा पविद्धं त्वत्कीर्तनात् तमैवासुभिदामुपैति वल्गत्तुरङ्गगजगर्जितभीमनादमाजौ बलं बलवतामपि भूपतीनाम् उद्यत्तिवाकरमयूखशिखा पविद्धं त्वत्कीर्तनात् तमैवासुभिदामुपैति वल्गत्तुरङ्गगजगर्जितभीमनादमाजौ बलं बलवतामपि भूपतीनाम् उद्यत्तिवाकरमयूखशिखा पविद्धं त्वत्कीर्तनात् तमैवासुभिदामुपैति वल्गत्तुरङ्गगजगर्जितभीमनादमाजौ बलं बलवतामपि भूपतीनाम् उद्यत्तिवाकरमयूखशिखा पविद्धं त्वत्कीर्तनात् तमैवासुभिदामुपैति वल्गत्तुरङ्गगजगर्जितभीमनादमाजौ बलं बलवतामपि भूपतीनाम् उद्यत्तिवाकरमयूखशिखा पविद्धं त्वत्कीर्तनात् तमैवासुभिदामुपैति वल्गत्तुरङ्गगजगर्जितभीमनादमाजौ बलं बलवतामपि भूपतीनाम् उद्यत्तिवाकरमयूखशिखा पविद्धं त्वत्कीर्तनात् तमैवासुभिदामुपैति वल्गत्तुरङ्गगजगर्जितभीमनादमाजौ बलं बलवतामपि भूपतीनाम् उद्यत्तिवाकरमयूखशिखा पविद्धं त्वत्कीर्तनात् तमैवासुभिदामुपैति वल्गत्तुरङ्गगजगर्जितभीमनादमाजौ बलं बलवतामपि भूपतीनाम् उद्यत्तिवाकरमयूखशिखा पविद्धं त्वत्कीर्तनात् तमैवासुभिदामुपैति वल्गत्तुरङ्गगजगर्जितभीमनादमाजौ बलं बलवतामपि भूपतीनाम् उद्यत्तिवाकरमयूखशिखा पविद्धं त्वत्कीर्तनात् तमैवासुभिदामुपैति वल्गत्तुरङ्गगजगर्जितभीमनादमाजौ बलं बलवतामपि भूपतीनाम् उद्यत्तिवाकरमयूखशिखा पविद्धं त्वत्कीर्तनात् तमैवासुभिदामुपैति वल्गत्तुरङ्गगजगर्जितभीमनादमाजौ बलं बलवतामपि भूपतीनाम् उद्यत्तिवाकरमयूखशिखा पविद्धं त्वत्कीर्तनात् तमैवासुभिदामुपैति वल्गत्तुरङ्गगजगर्जितभीमनादमाजौ बलं बलवतामपि भूपतीनाम् उद्यत्तिवाकरमयूखशिखा पविद्धं त्वत्कीर्तनात् तमैवासुभिदामुपैति वल्गत्तुरङ्गगजगर्जितभीमनादमाजौ बलं बलवतामपि भूपतीनाम् उद्यत्तिवाकरमयूखशिखा पविद्धं त्वत्कीर्तनात् तमैवासुभिदामुपैति वल्गत्तुरङ्गगजगर्जितभीमनादमाजौ बलं बलवतामपि भूपतीनाम् उद्यत्तिवाकरमयूखशिखा पविद्धं त्वत्कीर्तनात् तमैवासुभिदामुपैति वल्गत्तुरङ्गगजगर्जितभीमनादमाजौ बलं बलवतामपि भूपतीनाम् उद्यत्तिवाकरमयूखशिखा पविद्धं त्वत्कीर्तनात् तमैवासुभिदामुपैति वल्गत्तुरङ्गगजगर्जितभीमनादमाजौ बलं बलवतामपि भूपतीनाम् उद्यत्तिवाकरमयूखशिखा पविद्धं त्वत्कीर्तनात् तमैवासुभिदामुपैति वल्गत्तुरङ्गगजगर्जितभीमनादमाजौ बलं बलवतामपि भूपतीनाम् उद्यत्तिवाकरमयूखशिखा पविद्धं त्वत्कीर्तनात् तमैवासुभिदामुपैति वल्गत्तुरङ्गगजगर्जितभीमनादमाजौ बलं बलवतामपि भूपतीनाम् उद्यत्तिवाकरमयूखशिखा पविद्धं त्वत्कीर्तनात् तमैवासुभिदामुपैति
वल्गत्तुरङ्गगजगर्जितभीमनादमाजौ बलं बलवतामपि भूपतीनाम् उद्यत्तिवाकरमयूखशिखापविद्धं त्वत्कीर्तनात् तमैवासुभिदामुपैति वल्गत्तुरङ्गगजगर्जितभीमनादमाजौ बलं बलवतामपि भूपतीनाम् उद्यत्तिवाकरमयूखशिखापविद्धं त्वत्कीर्तनात् तमैवासुभिदामुपैति वल्गत्तुरङ्गगजगर्जितभीमनादमाजौ बलं बलवतामपि भूपतीनाम् उद्यत्तिवाकरमयूखशिखापविद्धं त्वत्कीर्तनात् तमैवासुभिदामुपैति वल्गत्तुरङ्गगजगर्जितभीमनादमाजौ बलं बलवतामपि भूपतीनाम् उद्यत्तिवाकरमयूखशिखापविद्धं त्वत्कीर्तनात् तमैवासुभिदामुपैति वल्गत्तुरङ्गगजगर्जितभीमनादमाजौ बलं बलवतामपि भूपतीनाम् उद्यत्तिवाकरमयूखशिखापविद्धं त्वत्कीर्तनात् तमैवासुभिदामुपैति वल्गत्तुरङ्गगजगर्जितभीमनादमाजौ बलं बलवतामपि भूपतीनाम् उद्यत्तिवाकरमयूखशिखापविद्धं त्वत्कीर्तनात् तमैवासुभिदामुपैति वल्गत्तुरङ्गगजगर्जितभीमनादमाजौ बलं बलवतामपि भूपतीनाम् उद्यत्तिवाकरमयूखशिखापविद्धं त्वत्कीर्तनात् तमैवासुभिदामुपैति वल्गत्तुरङ्गगजगर्जितभीमनादमाजौ बलं बलवतामपि भूपतीनाम् उद्यत्तिवाकरमयूखशिखापविद्धं त्वत्कीर्तनात् तमैवासुभिदामुपैति वल्गत्तुरङ्गगजगर्जितभीमनादमाजौ बलं बलवतामपि भूपतीनाम् उद्यत्तिवाकरमयूखशिखापविद्धं त्वत्कीर्तनात् तमैवासुभिदामुपैति वल्गत्तुरङ्गगजगर्जितभीमनादमाजौ बलं बलवतामपि भूपतीनाम् उद्यत्तिवाकरमयूखशिखापविद्धं त्वत्कीर्तनात् तमैवासुभिदामुपैति वल्गत्तुरङ्गगजगर्जितभीमनादमाजौ बलं बलवतामपि भूपतीनाम् उद्यत्तिवाकरमयूखशिखापविद्धं त्वत्कीर्तनात् तमैवासुभिदामुपैति वल्गत्तुरङ्गगजगर्जितभीमनादमाजौ बलं बलवतामपि भूपतीनाम् उद्यत्तिवाकरमयूखशिखापविद्धं त्वत्कीर्तनात् तमैवासुभिदामुपैति वल्गत्तुरङ्गगजगर्जितभीमनादमाजौ बलं बलवतामपि भूपतीनाम् उद्यत्तिवाकरमयूखशिखापविद्धं त्वत्कीर्तनात् तमैवासुभिदामुपैति वल्गत्तुरङ्गगजगर्जितभीमनादमाजौ बलं बलवतामपि भूपतीनाम् उद्यत्तिवाकरमयूखशिखापविद्धं त्वत्कीर्तनात् तमैवासुभिदामुपैति वल्गत्तुरङ्गगजगर्जितभीमनादमाजौ बलं बलवतामपि भूपतीनाम् उद्यत्तिवाकरमयूखशिखापविद्धं त्वत्कीर्तनात् तमैवासुभिदामुपैति वल्गत्तुरङ्गगजगर्जितभीमनादमाजौ बलं बलवतामपि भूपतीनाम् उद्यत्तिवाकरमयूखशिखापविद्धं त्वत्कीर्तनात् तमैवासुभिदामुपैति वल्गत्तुरङ्गगजगर्जितभीमनादमाजौ बलं बलवतामपि भूपतीनाम् उद्यत्तिवाकरमयूखशिखापविद्धं त्वत्कीर्तनात् तमैवासुभिदामुपैति वल्गत्तुरङ्गगजगर्जितभीमनादमाजौ बलं बलवतामपि भूपतीनाम् उद्यत्तिवाकरमयूखशिखापविद्धं त्वत्कीर्तनात् तमैवासुभिदामुपैति वल्गत्तुरङ्गगजगर्जितभीमनादमाजौ बलं बलवतामपि भूपतीनाम्
उद्यद्दिवाकरमयूखशिखापविद्धं त्वत्कीर्तनात् तमैवासुभिदामुपैति वल्गत्तुरङ्गगजगर्जितभीमनादमाजौ बलं बलवतामपि भूपतीनाम् उद्यद्दिवाकरमयूखशिखापविद्धं त्वत्कीर्तनात् तमैवासुभिदामुपैति वल्गत्तुरङ्गगजगर्जितभीमनादमाजौ बलं बलवतामपि भूपतीनाम् उद्यद्दिवाकरमयूखशिखापविद्धं त्वत्कीर्तनात् तमैवासुभिदामुपैति वल्गत्तुरङ्गगजगर्जितभीमनादमाजौ बलं बलवतामपि भूपतीनाम् उद्यद्दिवाकरमयूखशिखापविद्धं त्वत्कीर्तनात् तमैवासुभिदामुपैति वल्गत्तुरङ्गगजगर्जितभीमनादमाजौ बलं बलवतामपि भूपतीनाम् उद्यद्दिवाकरमयूखशिखापविद्धं त्वत्कीर्तनात् तमैवासुभिदामुपैति वल्गत्तुरङ्गगजगर्जितभीमनादमाजौ बलं बलवतामपि भूपतीनाम् उद्यद्दिवाकरमयूखशिखापविद्धं त्वत्कीर्तनात् तमैवासुभिदामुपैति वल्गत्तुरङ्गगजगर्जितभीमनादमाजौ बलं बलवतामपि भूपतीनाम् उद्यद्दिवाकरमयूखशिखापविद्धं त्वत्कीर्तनात् तमैवासुभिदामुपैति वल्गत्तुरङ्गगजगर्जितभीमनादमाजौ बलं बलवतामपि भूपतीनाम् उद्यद्दिवाकरमयूखशिखापविद्धं त्वत्कीर्तनात् तमैवासुभिदामुपैति वल्गत्तुरङ्गगजगर्जितभीमनादमाजौ बलं बलवतामपि भूपतीनाम् उद्यद्दिवाकरमयूखशिखापविद्धं त्वत्कीर्तनात् तमैवासुभिदामुपैति वल्गत्तुरङ्गगजगर्जितभीमनादमाजौ बलं बलवतामपि भूपतीनाम् उद्यद्दिवाकरमयूखशिखापविद्धं त्वत्कीर्तनात् तमैवासुभिदामुपैति वल्गत्तुरङ्गगजगर्जितभीमनादमाजौ बलं बलवतामपि भूपतीनाम् उद्यद्दिवाकरमयूखशिखापविद्धं त्वत्कीर्तनात् तमैवासुभिदामुपैति वल्गत्तुरङ्गगजगर्जितभीमनादमाजौ बलं बलवतामपि भूपतीनाम् उद्यद्दिवाकरमयूखशिखापविद्धं त्वत्कीर्तनात् तमैवासुभिदामुपैति वल्गत्तुरङ्गगजगर्जितभीमनादमाजौ बलं बलवतामपि भूपतीनाम् उद्यद्दिवाकरमयूखशिखापविद्धं त्वत्कीर्तनात् तमैवासुभिदामुपैति वल्गत्तुरङ्गगजगर्जितभीमनादमाजौ बलं बलवतामपि भूपतीनाम् उद्यद्दिवाकरमयूखशिखापविद्धं त्वत्कीर्तनात् तमैवासुभिदामुपैति वल्गत्तुरङ्गगजगर्जितभीमनादमाजौ बलं बलवतामपि भूपतीनाम् उद्यद्दिवाकरमयूखशिखापविद्धं त्वत्कीर्तनात् तमैवासुभिदामुपैति वल्गत्तुरङ्गगजगर्जितभीमनादमाजौ बलं बलवतामपि भूपतीनाम् उद्यद्दिवाकरमयूखशिखापविद्धं त्वत्कीर्तनात् तमैवासुभिदामुपैति